సంఘాధని ఏమి గుంగురు రాన కష్టగణవో గంటరవో ఘర్ఘర తాళకాహల డుండురీత డంబరు ఝడకాచ వంశిధ్వని सर्वे वाक्य गणेशु वच सहिते स्फुर्वन्तु ते मङ्गलम् शुभं करोति कल्याणम् आरोग्यम् धनसम्पदाम् शत्रुवृद्धिविनाशाय दीपं ज्योति नमस्तुते ॐ नमो भगवते वासुदेवाय नमः पतितानां पतितोऽहम् त्वमेव पापहारक पावन पुरुषा देहि मे निष्ठादिवहो नारायणं परादेवं नारायणं पराक्षरं नारायणं परागतिं नारायणं परामुक्ति रामं नारायणं नित्यं मुकुन्दं